तस्य हीनं विधातर्मां कथं पश्यन् न दूयसे सिक्तं स्वयमेव स्नेहात् बन्ध्यमाश्रमवृक्षकं तया हीनं विधातः मां कथं पश्यन् न दूयसे सिक्तं स्वयम् इव स्नेहात् बन्ध्यम् आश्रमवृक्षकम्। वसिष्ठः एव दिलीपं पृष्टवान् किल, कुशलप्रश्नं कृतवान्। कथमसि त्वं, योगक्षेमं कथम् अस्ति, राज्यपरिपालने चिन्ता भवति वा इत्यादिकं पृष्टवान्। पूर्वपीठिकामपि दिलीपः स्थापितवान्। इदानीं त्वया एव सर्वं मङ्गलं भवति, त्वया एव सर्वं समीचीनं चलति इत्यादिकं कृत्वा, परन्तु हे विधातः, हे विधातः सृष्टिकर्ता, सृष्टिकर्ता समानः त्वम् इत्यर्थः। हे विधातः वसिष्ठ महामुने, सृष्टिकर्ता समानः त्वम् इति कृत्वा त्वामेव अहं पृच्छामि। तया सन्तत्या इत्यर्थः, तया हीनं सन्ततिहीनं मां पश्यन्, मां दृष्ट्वा, मम एतादृशस्थितिं दृष्ट्वा कथं त्वं न दूयसे, त्वं न पीडाग्रस्तः असि। दूयसे नाम पीड्यसे इत्यर्थः। कथं दुःखं न प्राप्नोषि, अहं निरपत्यः, मां दृष्ट्वा दयाभावः न भवति वा इति कृत्वा तत्र उपमा दीयते कविना। तयाहीनं सन्तत्याहीनं मां पश्यन् दृष्ट्वा हे विधातः, सृष्टिकर्ता ब्रह्मसमानः, किमर्थं विधातः इति पदप्रयोगः कृतः कविना। धातः सृष्टिकर्ता ब्रह्मसमानः त्वं, त्वं तु मम सन्तति प्राप्तिं कारयितुं शक्नोषि इत्यर्थः। एवमर्थे प्रयुक्तः। स्नेहात् स्वयं सिक्तं वन्ध्यम् आश्रमवृक्षकं दृष्ट्वा न दूयसे किम् इत्येव अर्थः। स्वयं सिक्तं स्वयं वर्धितं स्नेहात् प्रेम्णा, प्रेमवशात्, प्रियवशात् स्वयमेव सिक्तं नाम सेकं कृत्वा अन्य खाद्यपदार्थानि तत्र दत्वा आश्रमवृक्षम्, आश्रमपोतं, पोतः वृक्षकः दृष्ट्वा अवन्ध्यं, वन्ध्यं, वन्ध्यं नाम निष्फलं वृक्षं दृष्ट्वा, वृक्षकं निष्फलं दृष्ट्वा स्नेहात् प्रेम्णा स्वयं सिक्तम् आश्रमवृक्षकं वन्ध्यं दृष्ट्वा कथं न दूयसे, कथं दुःख न भवति, दुःखं कथं न भवति, तादृशं मामपि निरपत्यं दृष्ट्वा कथं दुःखं न भवति तव इति पृच्छति। हे विधातः स्रष्टः, तया सन्तत्या हीनम् अनपत्यं मां स्नेहात् प्रेम्णा स्वयमेव सिक्तं जलसेकेन वर्धितं वन्ध्यम् अफलं, वन्ध्यः अफलः अवकेशी च इत्यमरः। आश्रमस्य वृक्षकं वृक्षपोतमिव पश्यन्, मरकण्, वृक्षकं नाम मरकण्, पश्यन् कथं न दूयसे, कथं परितप्यसे, कथं न परितप्यसे, मनसि तापः कथं न जायते। विधातः, विधातः इत्यनेन समर्थः अपि उपेक्षसे इति गम्यते। समर्थः पुत्रप्राप्तिं कारयितुं, पुत्रलाभं दातुं समर्थः त्वं, परन्तु उपेक्षा कृता, उपेक्षा, यू आर् इण्डिफरेण्ट् टु मी इत्यर्थः। तयाहीनं विनेता मां, विनेता इति अत्र विनेता इति, विनेता गुरुः इत्यर्थः, यः शिक्षां ददाति। तयाहीनं विनेता मां कथं पश्यन् न दूयते सिक्तं स्वयमिव स्नेहात् वन्ध्यमाश्रम वृक्षकं सन्तत्या वर्जितं माम् अवलोकयन् गुरुः केन प्रकारेण न सन्तप्यते। रीत्या आत्मना दत्तसेकं सन्तम् अफलम् आश्रम अल्पवृक्षमिव मां दृष्ट्वा कथं दूयसे। तयाहीनं विधातर्मां कथं पश्यन् न दूयसे सिक्तं स्वयमिव स्नेहात् वन्ध्यमाश्रमवृक्षकम्।